ॐ इत्येकाक्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः। तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः। नत्वायं मुनयः सर्वे परं यान्ति दुरासदं। नकाररूपिणे मेधा दक्षिणामूर्तये नमः। मोहजालविनिर्मुक्तो ब्रह्म विद्याति यत्पदं। मोकाररूपिणे मेधा दक्षिणामूर्तये नमः। भवमाश्रित्य विद्वा न भवोह्य भवत्परा। भकाररूपिणे मेधा दक्षिणामूर्तये नमः। गगानकारवद्भान्ता मनुभात्यखिलं जगत्। गकाररूपिणे मेधा दक्षिणामूर्तये नमः। वटमूलनिवासो यो लोकानां प्रभुरव्ययः। वकाररूपिणे मेधा दक्षिणामूर्तये नमः। तेजोभिर्यस्य सूर्यो सौकालक्लुप्तिकरो भवेत्। तेकाररूपिणे मेधा दक्षिणामूर्तये नमः। दक्षति पुरसंहारे यः कालविषभञ्जने। दकाररूपिणे मेधा दक्षिणामूर्तये नमः। क्षिप्रभवति वाक्सिद्धिर्यन्नामस्मरणान्नृणां। क्षिकाररूपिणे मेधा दक्षिणामूर्तये नमः। नाकारव्याचो यः सुप्तं सन्दीपयति मे मना। नाकाररूपिणे मेधा दक्षिणामूर्तये नमः। मूर्तये ह्यष्टधा यस्य जगज्जन्मादिकारणं। मूकाररूपिणे मेधा दक्षिणामूर्तये नमः। तत्त्वं ब्रह्मासि परममिति यद्गुरुबोधितः। सरेपतात्मने मे मेधा दक्षिणामूर्तये नमः। येयं विदित्वा ब्रह्मद्या ऋषयो यान्ति निर्वृतिम्। एकाररूपिणे मेधा दक्षिणामूर्तये नमः। महतां देवमित्याहुर्निगमागमयोस्ति वा। मकाररूपिणे मेधा दक्षिणामूर्तये नमः। सर्वस्य जगतो ह्यन्त बहिर्यो व्याप्य संस्थितः। त्याकाररूपिणे मेधा दक्षिणामूर्तये नमः। त्वमेव जगतः साक्षी सृष्टिस्थित्यन्तकारणं। मेकाररूपिणे मेधा दक्षिणामूर्तये नमः। धामेति दातृसृष्ट्येर्यत्कारणं कार्यमुच्यते। धांकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रकृतेर्यत्परं ध्यात्वा तादात्मं याति वै मुनिः। विकाररूपिणे मेधा दक्षिणामूर्तये नमः। ज्ञानिनो यमुपास्यन्ति तत्त्वातीतं चिदात्मकम्। ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रज्ञा संजायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः। यस्य स्मरणमात्रेण नरो मुक्तः सम्बन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः। छवेर्यन्नेन्द्रियाण्या उर्विषयेष्विह जाड्यतां छकाररूपिणे मेधा दक्षिणामूर्तये नमः। स्वान्ते विदां जाडानां यो दुरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः। हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः। इति श्री मेधा दक्षिणामूर्ति मन्त्रवर्णपदस्तुति सम्पूर्णः। मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छ स्वाहा। ॐ इत्येकाक्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः। नत्वायं मुनयः सर्वे परं यान्ति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः। मोहजालविनिर्मुक्तो ब्रह्म विद्याति यत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः। भवमाश्रित्य विद्वा न भवोह्यभवत्परा भकाररूपिणे मेधा दक्षिणामूर्तये नमः। गगानकारवद्भ्रान्ता मनुभात्यखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः। वटमूलनिवासो यो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः। तेजोभिर्यस्य सूर्यो सौकालक्लुप्तिकरो भवेत् तेकाररूपिणे मेधा दक्षिणामूर्तये नमः। दक्षति पुरसंहारे यः कालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूर्तये नमः। क्षिप्रभवति वाक्सिद्धिर्यन्ना मस्मरणान्नृणां क्षिकाररूपिणे मेधा दक्षिणामूर्तये नमः। नाकारव्याचो यः सुप्तं सन्दीपयति मे मना नाकाररूपिणे मेधा दक्षिणामूर्तये नमः। मूर्तये ह्यष्टधा यस्य जगज्जन्मादिकारणम् मूकाररूपिणे मेधा दक्षिणामूर्तये नमः। तत्त्वं ब्रह्मासि परममिति यद्गुरुबोधितः सरेपतात्मने मे मेधा दक्षिणामूर्तये नमः। येयं विदित्वा ब्रह्मद्या ऋषयो यान्ति निर्वृतिम् एकाररूपिणे मेधा दक्षिणामूर्तये नमः। महतां देवमित्याहुर्नि गमागमयोस्ति वा मकाररूपिणे मेधा दक्षिणामूर्तये नमः। सर्वस्य जगतो ह्यन्त बहिर्यो व्याप्य संस्थितः त्याकाररूपिणे मेधा दक्षिणामूर्तये नमः। त्वमेव जगतः साक्षी सृष्टिस्थित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः। धामेति दातृसृष्ट्येर्यत्कारणं कार्यमुच्यते धांकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रकृतेर्यत्परं ध्यात्वा तादात्मं याति वै मुनिः विकाररूपिणे मेधा दक्षिणामूर्तये नमः। ज्ञानिनो यमुपास्यन्ति तत्त्वातीतं चिदात्मकं ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रज्ञा संजायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः। यस्य स्मरणमात्रेण नरो मुक्तः सम्बन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः। छवेर्यन्नेन्द्रियाण्या उर्विषयेष्विह जाड्यतां छकाररूपिणे मेधा दक्षिणामूर्तये नमः। स्वान्ते विदां जाडानां यो दुरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः। हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः। इति श्री मेधा दक्षिणामूर्ति मन्त्रवर्णपदस्तुति सम्पूर्णः। मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छ स्वाहा। ॐ इत्येकाक्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः। तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः। नत्वायं मुनयः सर्वे परं यान्ति दुरासदम्। नकाररूपिणे मेधा दक्षिणामूर्तये नमः। मोहजालविनिर्मुक्तो ब्रह्म विद्याति यत्पदम्। मोकाररूपिणे मेधा दक्षिणामूर्तये नमः। भवमाश्रित्य विद्वा न भवोह्य भवत्परा। भकाररूपिणे मेधा दक्षिणामूर्तये नमः। गगानकारवद्भान्ता मनुभात्यखिलं जगत्। गकाररूपिणे मेधा दक्षिणामूर्तये नमः। वटमूलनिवासो यो लोकानां प्रभुरव्ययः। वकाररूपिणे मेधा दक्षिणामूर्तये नमः। तेजोभिर्यस्य सूर्यो सौकालक्लुप्तिकरो भवेत्। तेकाररूपिणे मेधा दक्षिणामूर्तये नमः। दक्षति पुरसंहारे यः कालविषभञ्जने। दकाररूपिणे मेधा दक्षिणामूर्तये नमः। क्षिप्रभवति वाक्सिद्धिर्यन्ना मस्मरणान्नृणां। क्षिकाररूपिणे मेधा दक्षिणामूर्तये नमः। नाकारव्याचो यः सुप्तं सन्दीपयति मे मना। नाकाररूपिणे मेधा दक्षिणामूर्तये नमः। मूर्तये ह्यष्टधा यस्य जगज्जन्मादिकारणं। मूकाररूपिणे मेधा दक्षिणामूर्तये नमः। तत्त्वं ब्रह्मासि परममिति यद्गुरुबोधितः। सरेपतात्मने मे मेधा दक्षिणामूर्तये नमः। येयं विदित्वा ब्रह्मद्या ऋषयो यान्ति निर्वृतिम्। एकाररूपिणे मेधा दक्षिणामूर्तये नमः। महतां देवमित्याहुर्नि गमागमयोस्ति वा। मकाररूपिणे मेधा दक्षिणामूर्तये नमः। सर्वस्य जगतो ह्यन्त बहिर्यो व्याप्य संस्थितः। त्याकाररूपिणे मेधा दक्षिणामूर्तये नमः। त्वमेव जगतः साक्षी सृष्टिस्थित्यन्तकारणं। मेकाररूपिणे मेधा दक्षिणामूर्तये नमः। धामेति दातृसृष्ट्येर्यत्कारणं कार्यमुच्यते। धांकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रकृतेर्यत्परं ध्यात्वा तादात्मं याति वै मुनिः। विकाररूपिणे मेधा दक्षिणामूर्तये नमः। ज्ञानिनो यमुपास्यन्ति तत्त्वातीतं चिदात्मकं। ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः। प्रज्ञा संजायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः। यस्य स्मरणमात्रेण नरो मुक्तः सम्बन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः। छवेर्यन्नेन्द्रियाण्या उर्विषयेष्विह जाड्यतां छकाररूपिणे मेधा दक्षिणामूर्तये नमः। स्वान्ते विदां जाडानां यो दुरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः। हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः। इति श्री मेधा दक्षिणामूर्ति मन्त्रवर्णपदस्तुति सम्पूर्णः। मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छ स्वाहा।